श्रीगणेशाय नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहतुष्णिः ककुप्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्च दुःपदास्त्रिपदाजाश्च षट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमालिकयः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वानेभिरेरथ्यो नरश्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमन् ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यत्ने कृण्वन्ति विदथे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च च ज्योतिरन्तरमृतं प्रजासु यस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयो गुहि यस्मिन् प्रतिष्ठिता रचनाभाविवाराः यस्मिंश्चित्तगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरश्वानिव जन्मनुख्याने नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरं च विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वतः तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यम् उदावितत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पूरुकः पादोस्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्ध्वमुदयत्पूरुकः पादोश्चेहा भवत् पुनः ततो विक्रम विक्रामत्सासनानशने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अत्यर्जत पश्चात् भूमिमतो पुरः तस्माज्ञा सर्वभूतः संवृतं मृगदाज्यं वसुस्ताशक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माज्ञा सर्वभूतरिजः सामानिजनिरे छन्दागुंसिजनिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो भजनिरे तस्माजाता अजावयः तं यज्ञं वरेहि प्रोक्षन् पुरुकं जातमग्रतः तेन देवा अयजन्त साध्यारिकयश्च ये यत्पुरुकं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य च वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्रोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पूर्वेण हविका देवा जन्यमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मयितः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा चित्तिगन्तन्वाना अबध्नन् पूरुकं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभितद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिशरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरा तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आदभति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यास्य देवा असन्वशे श्रीशते लक्ष्मीश पत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपमसिनोऽभ्यातं ईशन्निकाणा मुम्मैकाण सर्वलोकं मैकाण हरिः ओम आशुहोशिशानो भृगभो न भीमो घनागनः शोभणशरिकणीनाम संक्रन्दनो निमिक एकवीरः शतगुंसेना अजयसाकमिन्द्रः संक्रन्दनेनानिमिकेन जिषुणा जुत्कारेण दुष्यवनेन जिषुणा तदिन्द्रेण जयतत सह त्वं जुधो नर इकुहस्तेन वृष्णा स इकुहस्तैः सनिकङ्गिभिर्वशी सकुशिष्टा स युध इन्द्रो गणेन सकुंसिष्ठति सोमपाबाहुसृधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमिणो जुधा जयन्नस्माकमेध्य वितारथानाम् बलविज्ञायस्तविरः प्रवीरः सहस्वान्वाजी सह मानवग्रह
अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोविता गोत्रभिदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं वा अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुष्यवनः पृतनाकाटयुद्धोष्माकगुं सेना अवतु प्रयुत्सो इन्द्र आसानेता बृहस्पतिर्दक्षिणाजन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीना जयन्तीना मरुतो जन्तु ब्रह्म इन्द्रश विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुषर्धौ ब्रह्म महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात उद्धरिकयमघवन्नायुधानि सत्त्वनामामकानामनाकुशि उद्वृत्रहन्वाजिना वाजिना नुद्रतानां जयता जन्तु घोखाः अस्माकमिन्द्रः समृते कुध्वजे कस्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताहवेको अमीकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानपे परेहि अभिप्रेहि निर्दहर्षुलोकैरन्धेनामित्रा तमसा सजन्ताम अवशिष्टा परापत सर्वे ब्रह्म सकुशिते गच्छामित्रान् प्रपद्य स्वामीकां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्वजच्छतो उग्रावः सन्तु बाहवो नादृख्या जता सथ असौजासेना मरुतः परे कामभ्यैति न ओजसा स्पर्धमाना ताङ्गोहत तमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः सर्वजच्छतो विश्वाः सर्वजच्छतो मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम उरोर्वर्यो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ओमा बिभ्राट् बृहतीवतु सौम्यं मध्वायुर्दधन्यपदा बविहृतं वातजूतोजो अभिरक्षति त्मना प्रजाः पपोकपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं येनापावकचक्षुषाभुर्णियन्तं जना अनु त्वं वरुणपशसि देव्यावध्वजो आगतगुं रथेन शूर्यध्वजा मध्वाजत्यगुं समञ्जाते तं प्रत्यथायं वेन शिद्रं देवानां तं प्रत्यथा पूर्वता विश्वधेमता ज्येष्ठतातिं बर्हि खतगुसर्विदं प्रतीचीनं व्यजनन्दो हसे धुनिमा शुञ्जयन्तमनुयाशु वर्धसे अयं वेनश्चोदय कृष्णिगर्भा ज्योतिर्जनायुरजसोऽभिमाने इममपाकुसङ्गमे सूर्यशशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्नाद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषष्टि विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिद्वे मनीखा जगद्गच्छवित्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते पशे तरर्विश्वदर्शतो ज्योतिस्कृतस्य सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकटोर्विततगुं सञ्जभार यदेदयुक्तहरितः सदस्तादादात्रीवासस्तनुतेऽसिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं किरणुते द्योरुपस्थे अनन्तमन्यदृशदृशपाजः कृष्णमन्यधरितः संहरन्ति बड्मः असि सूर्यबडादित्यमः असि महस्ते सतो महिमा पनशतेद्धा देवमः असि वत्सूर्यस्रवसामः असि सत्रा देवमः असि मह्ना देवानाम सूर्यः पुरोहितो विभज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुं हसः पिपिता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् श्रीगणेशाय नमः हरिः ओम नमस्ते रुद्रमन्यभूतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनूरघोरा पापकाशिनी दयानस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः यामि कुङ्गिरिशन्तहस्ते बिभकस्तवे शिवान् गिरित्रतां कुरुमा हि पुंसीः पुरुखं जगत शिवेन पचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनकुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैकागुहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः जः सदृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु वयो राज्ञोर्याम जाश्चते हस्तैकवः पराता भगवोपप विद्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इकव आभुरस्य निकङ्गधिः जाते हेतिर्मी धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विरणको विश्वतः अथो जैकुधिस्तवारे असमन्निधे हितम् अवतत्य धनुष्टुभुं सहस्राक्षशते कुधे निशीर्य सल्याना मुखा शिवो नः सुमना भव
नमस्त आयुधाय अनातताय विष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानमुक्षितं मानो बधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानसोकेतनये मान आयुहि मानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो बधीरिह विद्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शपिञ्जराय त्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पप्लुषाय व्याधिनेनानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कितायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चै घोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो पञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुसद्भ्यो मुषतां पतये नमो नमो सिमभ्यो नकञ्जरभ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायभ्यशवो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यशवो नमो नम आयुषद्भ्यो षद्भ्यशवो नमो नमो विसृजद्भ्यो विद्युद्भ्यशवो नमो नमः सुपद्भ्यो जागृभ्यशवो नमो नमः शयानेभ्य आसीनेभ्यशवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यशवो नमो नमः सभाभ्यः सभापतिभ्यशवो नमो नमो श्वेभ्यो श्वपतिभ्यशवो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यशवो नमो नम उगणास्त्रिगुंहतीभ्यशवो नमो नमो गणेभ्यो गणपतिभ्यशवो नमो नमो व्रातेभ्यो व्रातपतिभ्यशवो नमो नमो ग्रसेभ्यो ग्रसपतिभ्यशवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यशवो नमो नमः सेनाभ्यः सेनानिभ्यशवो नमो नमो रथिभ्यो अरथेभ्यशवो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यशवो नमो नमो महद्भ्यो अर्भकेभ्यशवो नमः नमः तक्षभ्यो रथकारेभ्यशवो नमो नमः कुलालेभ्यः कर्मारेभ्यशवो नमो नमो निकादेभ्यः पुञ्जिष्ठेभ्यशवो नमो नमः श्वनिभ्यो मृगयुभ्यशवो नमो नमः सुभ्यः स्वपतिभ्यशवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च शितिकण्ठाय च नमः कपतिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो रिहते च परखीयसे च नमो वृद्धाय च सवृद्धे च नमो क्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्व्याय च वसन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः भूर्भजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च वृद्ध्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च अवसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुकेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च भरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निखङ्गिणे च गुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च स्वतन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः उल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः ऊप्याय च भट्याय च नमो वीध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः आर्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः शप्याय च फेन्याय च नमः सिकत्याय च प्रवास्याय च नमः किकुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठ्याय च नमः स्थल्प्याय च गेह्याय च नमो हृदयाय च निवीप्याय च नमः काट्याय च गह्वरेष्ठाय च नमः
सुख्याय च हरित्याय च नमः वागुसभ्याय च रजस्याय च नमो लोप्याय च ओलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आकिदते च प्रकीदते च नमः इकुकिभ्यो धनुकिभ्य च वो नमो नमो वः कीरिकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिरहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां मा भेदमारोङ्मोचनः किञ्चनाममत इमा रुद्राय तवसे कपतिने क्षयद्वीराय प्रभरामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं वा जाते रुद्रशिवा तनूः शिवा विश्वाहा भेकजी शिवा रुद्रस्य भेकजी तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिवेणतु परित्वेकस्य दुर्मतिनकायोः अवस्थिरा मगवद्धतनुकमी धृष्टोकायत नयाय मृड मीधृतम शिवतम शिवो नः सुमना भव परमे भिक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रकं हेतयो न्यमस्मन्निव पन्तुताः सहस्राणि सहस्रसो बाहो सवहेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्याम् रेखागु सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवाधि रेखागु सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः रेखागु सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः रेखागु सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः रेखागु सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपदिनः रेखागु सहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलभृता आयुजुदः रेखागु सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि कङ्गिणः रेखागु सहस्रयोजने वधन्वानि तन्मसि जे नेखु विविध्यन्ति पात्रे खुपिबतो जनान्न रेखागु सहस्रयोजने वधन्वानि तन्मसि जयेतावन्तश्च भूयागु सहस्रस्तो रुद्राभितस्थिरे रेखागु सहस्रयोजने वधन्वानि तन्मसि नमोस्तु रुद्रेभ्यो जयति विजयकाम्बरिकविकवः तेभ्यो दश प्राचीर दश दक्षिणा दशपति चिरदशोधि चिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो हन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दधमः नमोस्तु रुद्रेभ्यो जेन्तरिक्षे जेकाम्पातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दशपति चिरदशोधि चिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो हन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दधमः नमोस्तु रुद्रेभ्यो जय पृथिव्यां जेकामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दशपति चिरदशोधि चिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो हन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दधमः हरिः ओम वयगुं सोमभृते तव मनस्तनूकु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुकस्व स्वाहैकते रुद्रभाग आकुते पशुः और्द्रमदीमहवदेवन्त्र्यम्बकं वा यथा नोपस्य संस्करद्यथा न हस्त्रेय संस्करद्यथानोऽभ्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं वा सुखं मेकाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं कृपारुगमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रा वसन्तेन परो मूजवतोधीः अवततधन्वापि नागावसः कृतिवासा अहिगुंसन्नः शिवोधीः त्रयायुखं जमदग्नेः कस्य पश्यत्रयायुखं यद्देवे कुल्यायुखं तन्नो अस्तु त्रयायुखं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः देवतयाम्यायुखेनाद्याय प्रजननाय रायस्पोकाय सुप्रजास्त्वाय सुवीर्याय हरिः ओम उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासवंशाभिवाच विक्षिपः स्वाहा अग्निकुं हृदयेनाशनिकुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वं तस्नाभ्यामीशानं मन्युना महादेवमन्तः हरिषप्येनो ग्रन्थेवं वरिष्ठुना वसिष्ठहरोः शृङ्गेनि घोषाभ्याम् उग्रल्लोहितेन मित्रगुंसो वृत्तेन रुद्रन्दोर्वत्येनेन्द्रं प्रक्रीडेन मरुतो न बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रश्यान्तः पार्श्वं महादेवस्य जकिच्छवस्य वनिष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा वेदोभ्यः स्वाहा वेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायुवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा
शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तताय स्वाहा घर्माय स्वाहा निकृते स्वाहा प्रायश्चित्ते स्वाहा भीर्गजाय स्वाहा जमाय स्वाहा अंतकाय स्वाहा वित्तवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा हरि ओम वरश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे गतुश्च मे स्वरश्च मे श्लोकश्च मे सर्वश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे चतुरेण कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे चतुरेण कल्पन्ताम् ओजश्च मे सहश्च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे वरुमुखि च मे शरीराणि च आयुश्च मे जरा च मे चतुरेण कल्पन्ताम् ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिकिमा च मे द्रागिमा च मे वृद्धं च मे वृद्धिश्च मे चतुरेण कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगञ्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे बोधश्च मे जातं च मे जनिक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे जनेन कल्पन्ताम् ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसोश्च मे स्थिरं च मे लयश्च मे जनेन कल्पन्ताम् संच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जनेन कल्पन्ताम् ऊच्च मे सोदृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सखिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जयत्रञ्च महोद्भिर्यञ्च मे जनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे उयवञ्च मे क्षितञ्च मे नञ्च मे सुश्च मे जनेन कल्पन्ताम् वितञ्च मे वेद्यञ्च मे भूतञ्च मे भविख्यञ्च मे सुगञ्च मे सुपथ्यञ्च मरिद्धञ्च मरिद्धिश्च मे कृतञ्च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पन्ताम् प्रियश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मृगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे वसूराश्च मे जनेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे तपुच मे जनेन कल्पन्ताम् अग्निशम आपश्च मे विरुद्धश्च म ओपधयश्च मे कृष्णपश्चाश्च मे कृष्णपश्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जनेन कल्पन्ताम् वसुच मे वसतिश्च मे कर्म च मे शतिश्च मे अर्थश्च म एमश्च म इत्याच मे गतिश्च मे जनेन कल्पन्ताम् अग्निशम इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊका च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वचा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जनेन कल्पन्ताम् अपुंसश्च मे रश्मिश्च मे राभश्च मे धिपतिश्च म उपांशुश्च मे इन्द्रजामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे जनेन कल्पन्ताम् आग्रयुश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्निश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्नीवतश्च मे हारियोजनश्च मे जनेन कल्पन्ताम् स्रुचश्च मे जमसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवडी च मे भूतभृच म आधवनीयश्च मे वेदिश्च मे वरिश्च मे वपृतश्च मे स्वकाकारश्च मे जनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कर्श्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सकलयो दिशश्च मे जनेन कल्पन्ताम् व्रतञ्च मे ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्ध्वष्टिः मे बृहद्रथन्तरे च मे जनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्र च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जनेन कल्पन्ताम्
चतुस्रश्चमे षोडशमे द्वादशमे द्वादशमे षोडशमे षोडशमे विंशतिश्चमे चतुर्विंशतिश्चमे चतुर्विंशतिश्चमे षाविंशतिश्चमे षाविंशतिश्चमे द्वात्रिंशतिश्चमे द्वात्रिंशतिश्चमे षट्त्रिंशतिश्चमे षट्त्रिंशतिश्चमे चत्वारिंशतिश्चमे चतुश्चत्वारिंशतिश्चमे चतुश्चत्वारिंशतिश्चमे षट्चत्वारिंशतिश्चमे तत्रेण कल्पन्ताम रविश्चमे द्रविश्चमे द्वितीयवार्चमे द्वितीयोहीचमे पञ्चाविश्चमे पञ्चावीचमे त्रिवत्सश्चमे त्रिवत्साचमे तृतीयवार्चमे तृतीयोहीचमे तत्रेण कल्पन्ताम अष्टवार्चमे अष्टौहीचम उक्षाचमे वशाचमे भवश्चमे वेहश्चमे निर्वाश्चमे धेनुश्चमे तत्रेण कल्पन्ताम वाजाय स्वाहा वृषभाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा पदये स्वाहा हे मुक्ताय स्वाहा मुक्ताय वैनपुंसिनाय स्वाहा वीनपुंसिन आद्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा ईयन्ते राणिग्राय जन्तासि जमन ऊर्जे त्वा विष्टे त्वा प्रजानान्त्वाधिपत्याय आयुर्जनेन कल्पतां प्राणो जनेन कल्पतां चक्षुर्जनेन कल्पतां श्रोत्रं जनेन कल्पतां वाग्जनेन कल्पतां मनोजनेन कल्पतां आत्मा जनेन कल्पतां ब्रह्मा जनेन कल्पतां ज्योतिर्जनेन कल्पतां गुस्वर्जनेन कल्पतां कृष्णं जनेन कल्पतां जन्यो जनेन कल्पतां स्तोमश्च जजुश्च सामश्च बृहच्च रथन्तरञ्च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वे स्वाहा हरि ओम मारिचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामं प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे चित्रं चक्षुषो हृदयस्य मनसो वातन्द्रणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य चष्पतिः भूर्भुवः स्वः कया ऋषिद्र आभूदूती सदा हृतः सखा कया सचष्टया भृता तस्त्वा सत्यो मदा नाम गोहिष्ठो वसदन्धसः दृढाचिदारुजिर्वसु अभिपुनः सखीनामविता चरित्रेणाम शतं भवास्योतिः कया तन्न उद्याभिप्रबन्धसे विखन्न कया स्तोत्रभ्य आवर इन्द्रो विश्वसिराजति शन्नो वस्तुधिपते शञ्चरस्पते शन्नो मित्रः शंवरुणः सन्नो भवत्वर्जमा सन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः सन्नो पातः भवता गुसन्नस्तपत सूर्यः सन्नः कणिकदेवः पर्जन्यो अभिवरिगतो आहानिशं भवन्तु नः शकुं रात्रिः परिधीयताम सन्न इन्द्राग्निः भवतामगोभिः शन्न इन्द्रा वरुणारातभ्या शन्न इन्द्रा पूकणाभाजसादोषमिन्द्रा सोमा सुविताय शञ्जोः शन्नो देवीरविष्णय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः स्योना पृथिविनो भवानक्षरा निवेशनी जच्छानः सर्वसप्रहाः आपो हितावयो भूस्तान ऊर्जे दधातरा महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हरः सतीशतीरिव मातरः तस्मा अरङ्गमामवोजसजयाय जिन्वथ आपो जनयथा जनः द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि त्रिगोहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे त्रिते त्रिगोहमा ज्योते सन्दृशिजिव्या संज्योते सन्दृशिजिव्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्वचिके अन्यास्ते अस्मतरन्तु हेतयः पावको सभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्र्यान आपो भयः सन्तु दुर्मित्र्यास्तस्मै सन्तु जोऽस्मान् वेष्टिजं च वयं विद्मः तच्चक्षुर्देव हितं पुरस्ता शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृतस्रवाः स्वस्ति नः भूखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओकधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः परिसः सन्तु मह्यम् विष्णोरराटमसि विष्णोः श्नप्तेस्तु विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता पातो देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्त्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामास्य स्वधितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः
निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्मोकाय सुप्रजास्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासव जतभद्रं तन्न आसव द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे कामवायिकुवेदानाकुलतो यस्साम सर्वे काम्येव हिनमेतद्वेदानाकुलसेना विकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीद परमेश्वर प्रसीद शिवशङ्कर अनेन कृतेन श्रीरुद्राभिषेकपाठकर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां न मम श्रीसाम्ब सदाशिवार्पणमस्तु। श्रीगणेशाय नमः। हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहतुष्णिः ककुप्सूचिभिः शम्यन्तु त्वा द्विपदा चाश्च दुःपदा त्रिपदा चाश्च षट्पदाः विछन्दा चाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्थामनुदृश्य धीरा अन्वानेभिरेरत्यो नरश्मिन्न यजाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमन् ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यत्ने कृण्वन्ति विदधे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयोगुः यस्मिन् प्रतिष्ठिता रचनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरश्वानिव जन्मनुख्याने नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम सहस्रशीलिका पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वतस्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उदावितत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पूरुकः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपूरुकः पादोस्येहा भवत् पुनः ततो विक्रमं विक्रामस्सासनान शने अभि ततो विराट जायत विराजो अधिपूरुकः स जातो अत्यर्जत पश्चात् भूमिमतो पुरः तस्मादन्या सर्वभूतः संवृतं मृगदाज्यम् वसुस्ताशक्रे वायव्या नारण्या ग्राम्याश्च ये तस्मादन्या सर्वभूतरिजः सामानि जनिरे छन्दागुंसि जनिरे तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्मादस्माजाता अजावयः तं यज्ञं वरेहि प्रोक्षन् पुरुकं जातमकृतः तेन देवा अयजन्त साध्यारिकयश्च ये यत्पुरुकं व्यदधुः कथिताभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य च वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्रोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पूर्वेण हविका देवा जन्यमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मयितः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जतिगन्तन्वाना अबध्नन् पूरुकं पशुम् जतनेन जनिमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभीतरूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिशरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरा तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आदवति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् तस्त्वैवं ब्राह्मणो विद्यास्य देवा असन्वशे श्रीशते लक्ष्मीश पत्न्यां अहोरात्रे पार्श्वे नक्षत्राणि रूपमसि नोऽभ्यातं वा ईशन्निकाण मम्मयिकाण सर्वलोकं मयिकाण
हरिः ओम आशुभूषिशानो भृगभो न भीमो घनागनः शोभणशरिकणीनाम सङ्क्रन्दनो निमिक एकवीरः शतकुंसेना अजयसाकमिन्द्रः सङ्क्रन्दनेनानिमिकेन जिषुणा जुत्कारेण दुष्यवनेन धिषुणा तदिन्द्रेण जयत सहत्वं जुधो नर इकुहस्तेन वृष्णा स इकुहस्तैः सनिकङ्गिभिर्वशी सकुशिष्टा स युध इन्द्रो गणेन सकुं सृष्टति सोमपाबाहुसृधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रा अपबाधमानः प्रपञ्चन् सेनाः प्रमिणो जुधा जयन्नस्माकमेध्य वितारथानाम् बलविज्ञास्तविरः प्रवीरः सहस्वान्वाजी सह मानवग्रह अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुष्यवनः प्रदनाकाटयित्योष्माकगुं सेना अवतु प्रयुत्सो इन्द्र आसानेता बृहस्पति दक्षिणाजिज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीना जयन्तीनामरुतो जन्तु ब्रह्म इन्द्रश विष्णो वरुणस्य राज्ञ आदित्यानामरुताघुषर्तौ ब्रह्म महामनसां भुवनचवानां घोघो देवानां जयतामुदस्थात उद्धरिकयमघवन्नायुधान्विसद्वनामामकानामनाकुषि उद्वृत्रहन्वाजिना वाजिना नुद्रतानां जयता जन्तु घोघाः अस्माकमिन्द्रः समृते कुध्वजे कस्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताह वेगो अमीकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानभे परेहि अभिप्रेहि निर्दहर्षुलोकैरन्धेनामित्रास्तमसा सजन्ताम् अवशिष्टा परापत सर्वे ब्रह्म सकुशिते गच्छामित्रान् प्रपद्य स्वामीकां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्वजच्छतो उग्रावः सन्तु बाहवो नादृढ्या जता सथ असौजासेना मरुतः परे कामभ्यैति न ओजसा स्पर्धमाना ताङ्गोहत तमसा पव्रतेन जतामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः सर्वजच्छतो विश्वाः सर्वजच्छतो मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम उरोर्वर्यो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ओम बिभ्राट् बृहतीवतु सौम्यं मध्वायुर्दधत्यपता भविहृतम् वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोकपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् येनापावकचक्षुषाभुर्नियन्तं जना अनु त्वं वरुणपशसि देव्यावध्वजो आगतगुं रथेन सूर्यध्वजा मध्वाजत्यगुं समञ्जाते तं प्रत्यथायं वेन शिरं देवानाम् तं प्रत्यथा पूर्वता विश्वधेमता ज्येष्ठतातिं बर्हि खतकुसर्विदम् प्रतीचीनं व्यजनन्दोहसे धुनिमा शुञ्जयन्तमनुयाशु वर्धसे अयं वेनश्चोदय कृष्णिगर्भा ज्योतिर्जनायुरजसोऽभिमाने इममपाकु सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदते सुषति विश्वानरः सविता देव एतु अपि जथा जुवानो मसथानो विश्वं जगदभिद्वे मनीखा जगद्गच्छवित्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते पशे तरर्विश्वदर्शतो ज्योतिस्कृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तहरितः सतस्तादादात्रीवासस्तनुतेऽसिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं किरणुते द्योरुपस्थे अनन्तमन्यदृशदृशपाजः कृष्णमन्यधरितः संहरन्ति बड्मः असि सूर्यबडादित्यमः असि महस्ते सतो महिमा पनशतेद्धा देवमः असि वत्सूर्यसर्वसा महा असि सत्रा देवमः असि मह्ना देवानाम सूर्यः पुरोहितो विभज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुं हसः पिबृता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् श्रीगणेशाय नमः हरिः ओम नमस्ते रुद्रमन्यभूतोतैकवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवातनूरघोरा पापकाशिनी दयानस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिकुं गिरिशन्तहस्ते बिभर्गस्तवे शिवाङ्गिरित्रतां कुरुमा हि पुंसीः पुरुकं जगत शिवेन पचशा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदक्ष्मपुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अयुंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः ये चैनकुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैकागुहेण ईमहे असौजोपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः जः सदृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः
प्रमुञ्च धन्वनस्तुं वयोराज्ञोर्जाम जाश्चते हस्तैकवः पराता भगवोपप विद्यन्दनुः कप्रतिनो विशल्यो बाणवा उद अनेसन्नस्य जायिकव आभुरस्य निकङ्गधिः जाते हेतिर्मी धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज हरिते धन्वनो हेतिरस्मान् विरणको विश्वतः अथो जयकुधिस्तवारे असमन्निधे हितम् अवदत् धनुष्टुपुं सहस्राक्षशते कुधे ऋषिर्जसल्याना मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानो क्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानसोकेतन ये मान आयुखि मानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो बधीरिह विद्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शपिञ्जराय त्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पप्लुषाय व्याधिनेनानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चे घोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय दिव्याधीन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो पञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंसदिभ्यो मुष्टां पतये नमो नमो सिमभ्यो नतञ्जरभ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयुषद्भ्यो सिद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्युद्भ्यश्च वो नमो नमः सुपद्भ्यो जागृतश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनेभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणास्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गसेभ्यो गसपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निगादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः शनिभ्यो मृगयुभ्यश्च वो नमो नमः सुभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च शितिकण्ठाय च नमः कपतिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परकीयसे च नमो वृद्धाय च सवृद्धे च नमो क्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्व्याय च वसन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च भृन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च अवसान्याय च नमः उर्वरजाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुकेणाय च सुरथाय च नमः शूराय च भभेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च भरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निकङ्गिणे च गुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च स्वतन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः गोप्याय च भट्याय च नमो वीध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः आर्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः शप्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठ्याय च नमः तल्प्याय च गेह्याय च नमो हृदयाय च निवेप्याय च नमः काट्याय च गह्वरेष्ठाय च नमः
सुख्याय च हरित्याय च नमः पागुसभ्याय च रजस्याय च नमो लोप्याय च ओलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आकिदते च प्रकीदते च नमः इकुकिभ्यो धनुकिभ्य च वो नमो नमो वः कीलिकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षणत्केभ्यो नम आनिरहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तवसे कपदिने क्षयद्वीराय प्रभरामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं वा जाते रुद्रशिवा तनूः शिवा विश्वाहा भेकजी शिवा रुद्रस्य भेकजी तयानो मृडजीवसे परिणो रुद्रस्य हे त्रिवेणतु परित्वेकस्य दुर्मतिरकायोः अवतिरा मगवद्भ्यस्तनुकमी धृष्टोकायत नयाय मृड मीधृष्टम शिवतम शिवो नः सुमना भव परमे भिक्ष आयुधन्निधाय कृतिं वसान आचरपिनाकं बिभ्रदागहि विकिन्द्रविलोहित नमस्ते अस्तु भगवः जाते सहस्रकुं हेतयो न्यमस्मन्निव पन्तुताः सहस्राणि सहस्रसो बाहो सवहेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्यां रेखागुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि रेखागुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवकुं रुद्राहुपसृताः रेखागुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः रेखागुसहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः रेखागुसहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिकाशः कपदिनः रेखागुसहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय शैलकृता आयुजुदः रेखागुसहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहतानि कङ्गिणः रेखागुसहस्रयोजने वधन्वानि तन्मसि जेन्नेखु विविध्यन्ति पात्रे खुपिबतो जनान्न रेखागुसहस्रयोजने वधन्वानि तन्मसि जहेतावन्तश्च भूयागुसहस्रो रुद्रा वितस्तिरे रेखागुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जेति विजयकामरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश पतिचिर दशोदीचिर दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखां पातयिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोदीचिर दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोदीचिर दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः हरि ओम्।